चण्डी अष्टोत्तरशतनामावलि ॐ महेश्वर्यै नमः ॐ महादेव्यै नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलाय नमः ॐ लज्जायै नमः ॐ भगवत्यै नमः ॐ वन्द्याय नमः ॐ भवान्यै नमः ॐ पापनाशिन्यै नमः चंडिकाय नम ओं कालरात्र नम ओं भद्रका्यम ओं अपराजिताय नम ओं महाविद्याय नम ओं महामेधा नम ओं महामायाय नम ओं महाबलाय नम ओं नमः ॐ जयायै नमः ॐ दुर्गायै नमः ॐ मन्दारवनवासिन्यै नमः ॐ आर्यायै नमः ॐ नमः ॐ धात्रै नमः ॐ धात्र्यं महिषासुरघातिन्यै नमः ॐ सिद्धियै नमः ॐ बुद्धिदायै नमः नित्यायै नमः ॐ वरदायै नमः ॐ वरवर्णे्यै नमः ॐ अम्बिकायै नमः ॐ सुखदायै नमः ॐ सौम्यायै नमः ॐ जगन्मात्रे नमः ॐ शिवप्रियायै नमः ॐ भक्तसन्तापसंहर्यय नमः सर्वकामप्रपूर्णिन्यै नमः ॐ सर्वकामप्रपूर्णिन्यै नमः ॐ जगत्कर्यै नमः ॐ जगद्धात्र्यै नमः ॐ जगद्धात्र्यै नमः ॐ जगत्पालनर्पयायै नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ ीमायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ अपर्णायै नमः ॐ ललितायै नमः ॐ विद्यायै नमः ॐ पूर्णचन्द्रनिभाननायै नमः ॐ चामुण्डायै नमः ॐ चतुरायै नमः ॐ चन्द्रायै नमः गुणत्रयविभागिन्यै नमः ॐ हेरम्बजनन्यै नमः ॐ काल्यै नमः ॐ त्रिगुणायै नमः ॐ यशोधराय नमः ॐ गुमायै नमः ॐ कलशहस्तायै नमः ॐ दैत्यदर्पनिषोदिन्यै नमः ॐ बुद्ध्यै नमः ॐ कान्त्यै नमः ॐ क्षमायै नमः ॐ शान्त्यै नमः ॐ पुष्ट्यै नमः ॐ तुष्ट्यै नमः ॐ धृत्यै नमः ॐ मत्यै नमः ॐ भरायुधधायै नमः ॐ धीरायै नमः ॐ गौर्यै नमः ं शाकम्भर्यै नमः ॐ शिवायै नमः ॐ अष्टसिद्धिप्रदायै नमः ॐ वामायै नमः ॐ शिववामाङ्गवासिन्यै नमः ॐ धर्मदायै नमः ॐ धनदायै नमः ॐ कामदायै नमः ॐ मोक्षदायै नमः ॐ अपरायै नमः ॐ चिस्वरूपाय नमः ॐ चिदानन्दायै नमः ॐ जयश्रियै नमः ॐ जयदायिन्यै नमः ॐ सर्वमङ्गलमाङ्गल्याय नमः ॐ जगत्रयहितैषषिन्यै नमः ॐ शर्वाण्यै नमः ओम पर्वत्याय नमः ओम धन्यायै नमः ओम स्तनमात्रे नमः ओम अखिलेश्वर्यै नमः ओम प्रसन्नह पिहराय नमः ओम देव्यै नमः ओम सुभगायै नमः ओम कामरूपिण्यै नमः ओम निराकारायै नमः ॐ साकारायै नमः ॐ महाकाल्यै नमः ॐ सुरेश्वर्यै नमः ॐ शर्वाय नमः ॐ श्रय नमः ॐ ध्रुवायै नमः ॐ कृत्यायै नमः ॐ मृान्यै नमः ॐ भक्तवत्सलायै नमः ॐ सर्वशक्तिसमायुकायै नमः ॐ शरण्यायै नमः ॐ सत्यकामदायै नमः इति श्रीचण्डी अष्टोत्तरशतनामावली